కొత్తకోట మండలం శ్రీకోటిలింగేశ్వరదత్త దేవస్థానములో హనుమత్ జయంతి సందర్భంగా ఆలయంలో గల శ్రీఆంజనేయ స్వామికి పంచామృతాలతో మరియు సింధూరంతో అభిషేకం జరిపి ధూపదీప నైవేద్యాలతో మహామంగళహారతి సమర్పించడం జరిగింది. భక్తులు భక్తిశ్రద్ధలతో ఆంజనేయ స్వామిని దర్శించుకొని ప్రత్యేక పూజలు చేసి తీర్థప్రసాదాలు స్వీకరించారు. मन्युरिन्द्रो मन्युरेवासदेवो मन्युर्होता वरुणो जातवेदाः मन्युम् इष ईलते मानुषीर्याः पाहिनो मन्यु तवसा विदोषाः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षुस्सहस्रपादो सुभोप्याय स्वदमे तदे विश्वतस्तो वृष्ट्यं भवावाय सङ्गते क्षीरेणास्नापयामि क्षीरस्नानानन्तरम् ईशानस्रवविद्यानामीश्वरः सर्वभूतानां ब्रह्मादिब्रह्मणोदिब्रह्म शिवो मे सदा शिवों श्री अभयाञ्जनेय महास्वामिने नमो नमः। क्षीरेणास्नापयामि मूलेन शुद्धोदकेनास्नापयामि आप्यायस्वदमे तदे विश्वतस्तो वृष्ट्यं भवावासङ्गते क्षीरेणास्नापयामि क्षीरस्नानानन्तरम् ईशान सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मादिब्रह्मणोदिब्रह्म शिवो मे अस्तु सदा शिवों सहस्रशीर्षा वृतः सहस्राक्षस आपोपायतमा संसिलमेव स्वप्रजक्प्रयासोपदस्यामिकामिकुं सृजेयमितेः नारिकेलसलिलेनास्नापयामि मूलेन शुद्धोदकेनास्नापयामि आपोपायतमा संसिलमेव स्वप्रजक् पवित्रेण विजर्शनिः यः पोदा स पुनातुमा पुनन्तमा देवजनाः पुनन्त विश्व आयवः जातवेदः पवित्रवतो पवित्रेण मुनाहिमा शुक्रेण देवदीत्यदु अग्ने कृत्वा कृतो कुम्रणो यत्ते भवितमर्चसि अग्ने तत्त्वं वेद पुष्पवान् मृजावान् भवते चन्द्रमा वापां पुष्पं पुष्पवान् मृजावान् वसुमान् भवते यो नक्षत्रमायतनं वेद आयतनवान् भवति यो वां पुष्पं वेद विश्वमृजावान् वसुमान् भवति चन्द्रमा वापां पुष्पं पुष्पमृजावान् वसुमान् भवति श्री अभयाञ्जनेय महास्वामिने नमो नमः। स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे नमः। मध्ये मध्ये पानसर्पयामस्तो वृक्षालयावे पादो वृक्षालयावे शुद्धाचमनीयं सम्मतो परन्दनादि महत्वदानेते एकदा ब्रह्मणोपहारते एकदेवजमानादित्येरो ददाते साम्राज्यं भोजं स्वाराज्यं वैराजो पारमे साम्राज्यं महाराज्यमाजवच्चम् आनन्दभावङ्गलन्द्रगाङ्गिराजानन्दन शुद्धा आदमनीयं समर्पयामि जगोपयाञ्जनेय भगवान् सर्वोपरक्षक सर्वेश्वर पंचमुखी आञ्जनेय वल्लभ गोविन्द गोविन्द पंचमुखी आञ्जनेय वल्लभ गोविन्द